इदानीं वयम् अधोलिखितानां गमादीनां धातूनां प्रथमपुरुषस्य द्विवचने प्रयोगविषये आलोचनां करिष्यामः। तत्र आदौ गम् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति गच्छतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ विद्यालयं गच्छतः। अनन्तरं खाद् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति खादतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ मिष्टान्नं खादतः। अनन्तरं पा धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति पिबतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ चषकाभ्यां जलं पीबतः। अनन्तरं पठ् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति पठतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ मनोयोगेन पुस्तकं पठतः। अनन्तरं लिख् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति लिखतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ लेखनपत्रयोः लिखतः। अनन्तरं क्रीड् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति क्रीडतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ अङ्गणे कन्दुकेन क्रीडतः। अनन्तरं धाव् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति धावतः। अस्य वाक्ये प्रयोगः भवति एतौ बालकौ मार्गे वेगेन धावतः। अनन्तरं नृत् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति नृत्यतः। अस्य वाक्ये प्रयोगः भवति एतौ बालकौ अङ्गणे नृत्यतः। अनन्तरं हस् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति हसतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ अतीव प्रसन्नौ भूत्वा हसतः। अनन्तरं पत् धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति पततः। अस्य वाक्ये प्रयोगः भवति एतौ बालकौ क्षेत्रे अकस्मात् पततः। अनन्तरं गै धातुः तस्य प्रथमपुरुषस्य द्विवचने रूपं भवति गायतः। अस्य वाक्ये प्रयोगः भवति एतौ बालकौ गीतं गायतः। अनन्तरं दृश् धातुः अस्य प्रथमपुरुषस्य द्विवचने रूपं भवति पश्यतः। तस्य वाक्ये प्रयोगः भवति एतौ बालकौ आकाशे चन्द्रं पश्यतः। Please do like, comment and share this video to help Sanskrit lovers.